ॐ नमश्चण्डिकायै अथ अष्टमोऽध्यायः रक्तबीजवधः ध्यानम्। ॐ अरुणां करुणादरङ्गिदाक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतामयूखै अहमित्येव विभावये भवानी। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु शहीदेष्वसिरेश्वरः ततः कोपपराधीनचेता शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिः निध्यान्तु स्वबलैर्वृताः कोटिवीर्याणि 50 असुराणां कुलानि वै 100 कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कालगादौर्हृता मौर्याः कालकेयस्तथासुराः युद्धाय सज्ञा निध्यान्तो आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वनैः पूरयामास धरणी गगनान्तरं ततः सिंहो महानादम् अतीव कृतवान् नृपा घण्टास्वनेन तन्नादम् अम्बिका चोपबृंहयत् धनुर्ध्या सिंहघण्टानां नादा पूरितदिङ्मुखा निनादैर्भीषणैः काळी जिज्ञे विस्तारितानना तन्निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशं देवी सिंहस्तथा काळी सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपा विनाशाय सुरद्विषां भवायमरसिंहानाम् अतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनां तथैवेन्द्रस्य शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिः असुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयादा ब्रह्मणः शक्तिः ब्रह्माणी सा विधीयते माहेश्वरी वृषारूढा त्रिशूला वरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यान् अम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिः गिरिटोपरि संस्थिता शङ्खचक्रगदाशार्ङ्गगड्गहस्ताभ्युपाययो यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रतीतनुं नारसिंही नृसिंहस्य बिभ्रती सदृशं बभुः प्राप्ता तत्र षडाक्षेपक्षिप्तनक्षत्रसंहितिः वज्रहस्ता तदैवैन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिः ईशानो देवशक्तिभिः हन्यान्दमसुरा शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात्तो विनिष्क्रान्तादिभीषणा चण्डिका शक्ति अत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलम् ईशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावधिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिता त्रैलोक्यमिन्द्रो लभतां देवा सन्दोहविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छता बलाबले पाददच्छेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तो मच्छिवापिशितेन वा
यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः शर्वाख्यातं महासुराः अमर्षापूरिता जग्मुः यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्तिवृष्टिवृष्टिभिः ववर्षुरुद्धतामर्षाः तां देवीममरारयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयात्मादधनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काळी शूलपादविदारितान् हृद्वाङ्गपोदितांश्चान्यान् कुर्वती व्यचरत्तदा कमण्डलो जलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रोन् येन स्म धापति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघान कौमारी तथा शक्त्यादिकोपना ऐन्द्रीकुलिशपादेन शतशो दैत्यदानवाः पेतोर्विदारिदा भूमौ रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ताः दंष्टाग्रक्षतवक्षसः वराहमूर्त्या नृपतन् चक्रेण चावितारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरान् नारसिंही चचाराचौ नादपूर्णदिगम्बरा चण्डाटहासै असुराः शिवदूत्यभिदूषिताः पेतोर्विदारिता भूमौ तां च घातादसार्तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायर्विविधैः नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योधुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पततस्य शरीरतः समुत्पतति मेदिन्याः तत्प्रमाणो महासुरः युयुधे स गदा पाणिः इन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमदाडयत् कुलिशेनाहतस्याशु बहु शुस्रावशोणितं समुत्तुस्तुस्ततो योधाः तद्रुपास्तत्पराक्रमाः यावन्तपतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जाताः तद्वीर्यबलविक्रमाः ते चाभियुयुधस्तत्र पुरुषा रक्तसम्भवाः समं माधृभि अत्युग्रशस्त्रपाताधिभीषणं पुनश्च व्रजपादेन क्षतमस्य शिरो यदा बबाह रक्तं पुरुषाः ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरं वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगानकौमारी वाराही च तदासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चाभिगदया दैत्याः सर्वा एवाहनत्पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्तिशूलादिभिर्भुवि पपादयो वै रक्तौघः तेन सञ्चदसोऽसुराः तैश्चासुरासृक्सम्भूतैः असुरैः सकलं जगद् व्याप्तमासीत् ततो देवाः भयमाजगन्मरुत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच काळीं चामुण्डे विस्तीर्णं वदनं कुरु मच्चस्त्रपादसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्य
हन्यमाणस्त्वया चोग्राः न चोत्पश्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतं मुखेन काळिजग्रहे रक्तबीजस्य शोणितं ततो सा वाजघानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदापादोल्पिकामपि तस्या हतस्य देहात्तु बहु शुस्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गदा ये स्याः रक्तपातान्महासुराः तां चघाताद चामुण्डा बभौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसविरिष्टिभिः जघान रक्तबीजं तं चामुण्डापीतशोणितं सपपातमहीपृष्ठे शस्त्रसङ्गः समाहतः नीरक्तच्च महीपाला रक्तबीजो महासुरः ततस्ते हर्षमतुलम् अवापुस्तृदशा नृपा हते मातृगणस्तस्मिन् ननर्ता शृङ्मदोधतः ओमिति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये रक्तबीजवधो नाम अष्टमोऽध्यायः।